महर्षि कपिलाचार्य कृतघ्नो मेदिनीपतिः त्रिपदी त्रिदशाध्यक्ष महासृग कृतानन्तकृत्। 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 महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदि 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 त्रिदशाध्यक्ष महासृग कृतानन्तकृत्।